अजिनतण्डकमण्डलमेखला रुचिरपावनवामनमूर्तये नितजगत्त्रितयाय जितारये निगमवाक्पटवे वटवे नमः त्या नत्वा नारसिंहं लक्ष्मीवेङ्कटनायकं तथैव गुरुमध्वादीन् एकाकृपादसद्गुरून् वादिराजगुरुं वन्दे राघवेन्द्रं मम प्रियं गुरुविश्वेशतीर्थ्यं गुरुं गुरु विश्वप्रसन्नकम् सत्यात्मार्यं कुलगुरुम् ीन्द्रगुरुं भजे विद्याप्रसन्नतीर्तार्यं सुब्रह्मण्येश्वरं गुरुम् सुबुधीन्द्रगुरुं वन्दे राघवेन्द्रगुरुप्रियं पित्रानुग्रहतश्चैव हरिप्रेरणया तथा क्रोधिसंवत्सरे पुण्ये उत्तरे ह्ययने तथा शिशिरर्तौ शुक्लपक्षे तृतीये भानुवासरे रेवत्युडौ शुभे योगे लग्ने वृषभनामके पाल्गुणे कृष्णसान्निध्ये तैतिले करणेहनि श्रीसत्यमूर्तिमञ्जर्योः नौ ज्येष्ठस्य सुतस्य हि वटोर्विजयकृष्णस्य उपनीतिर्भविष्यति उपदिशामि तदाश्रुतिमातरं सुतमहं वटुरूपिकुमारकं स्वजनतर्पितदण्डलसत्करं सहितो मुदा पूर्णप्रज्ञे भुवि तत्त्वप्रसिद्धे विद्यापीठे गुरुविश्वेशक्षेत्रे नैरन्तर्यं संपावित्रे सम्पावित्रेऽलङ्कृते विप्रबालैः समायात समायात यूयं स्वजनबान्धवैः यथोपचारं स्वीकृत्य स्वाशीर्विस्तोषयन्तु नः